अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः एतद्दिवसीयोपाख्याने भवतां सर्वेषामपि स्वागतं व्याहरामि। महाकविमाघविरचिते शिशुपालवधे महाकाव्ये नारदनारायणयोः समागमानन्तरं भगवन्तं श्रीकृष्णमुद्दिश्य नारदस्य वचनानि सम्प्रति महाकविर्वर्णयन्नस्ति। तस्मिन्नेव प्रक्रमे आह निजौजसोज्जासयितुं जगद्रुहामुपाजिहीथा न महीतलं यदि समाहितैरप्यनिरूपितस्ततः पदं दृशस्याः कथमीश मादृशाम् इति नारदः भगवन्तं पृच्छति। हे प्रभो, हे कृष्ण, निजौजसा स्वतेजसा जगद्रुहां जगतां द्रुहः अथवा जगद्भ्यो द्रुह्यन्ति इति तत्र समासः कर्तव्यः, विग्रहः कर्तव्यः। क्रुधद्रुहेर्षियासूय इति सूत्रेण अत्र चतुर्थी आगच्छति। तस्मात् जगद्भ्यो द्रुह्यन्ति इति जगद्द्रुहः कंसादयः लोकविद्वेषकारिणः इति अभिप्रायः। लोकविद्वेषकारिणाम् उज्जासयितुं तान् हिंसितुमित्यर्थः। अत्र जासि निप्रहरण इत्यादिना कर्मणि शेषे षष्ठी भवति। तस्मात् कर्मार्थे एव अत्र षष्ठी विहिता। तस्मात् जगद्द्रुहां लोककण्टकान् इति अभिप्रायः। लोककण्टकान् उज्जासयितुं, हिंसितुं, नाशयितुम् इति अभिप्रायः। नाशयितुं महीतलं भूमिं न उपाजहीथाः। भूमौ त्वं यदि न अवतरेश्चेत्, यदि भवान् अवतारं न करोति स्म चेत्, भूभारहरणाय लोककण्टकानां विनाशाय यदि भवान् भूमौ अवतारं न करोति स्म चेत् तदा तर्हि समाहितैः समाधिनिष्ठैः इत्यर्थः। समाधिनिष्ठैः अपि अनिरूपितः ज्ञातुमशक्यः इत्यर्थः। समाधिनिष्ठैरपि ज्ञातुमशक्यः भवान् अथवा त्वम् अगृहीतः त्वम् ईशा हे प्रभो मादृशां चर्मचक्षुषाम् इति भावः। मादृशाम् अल्पज्ञानिनां दृशोः पदम् अर्थात् दृष्टिगोचरः कथं स्याः, कथं भवेत् भवान् मम दृष्टिगोचरः कथं वा भवितुमर्हति यदि त्वं भूमौ लोककण्टकानां संहाराय न अवतारम् अकरोः इति अस्य अभिप्रायः। तस्मात् यत्त्वम् अत्र लोके अवतरितः तेन अस्माकमेव लाभः इति पुनः स्ववाक्यं दृढयति यत् ममागमनप्रयोजनं तु नूनमेव विद्यते, भवद्दर्शनमेव ममागमनप्रयोजनम् इति नारदस्य अभिप्रायः। पुनश्च कथयति उपप्लुतं पातु मदो मदोद्धतैस्त्वमेव विश्वम्भर विश्वमीशिषे ऋते रवेः क्षालयितुं क्षमेतकः क्षपातमस्काण्डमलीमसंनभः इति। अपि च अस्याः भूमेः संरक्षणमपि त्वयैव कर्तुं शक्यते नान्येन केनचित् इति प्रतिपादयति। हे विश्वम्भर, विश्वं बिभर्ति पाति इति विश्वम्भरः विश्वत्राता इति अभिप्रायः। तत्सम्बुद्धौ हे विश्वम्भर, हे विश्वपालक, मदोद्धतैः अभिमानयुक्तैः दुष्टैः उपप्लुतं पीडितम् इत्यर्थः। कंसादिभिः मदोद्धतैः पीडितम् अधः विश्वं पातुम्, एतद्विश्वम् अमुं लोकं पातुं त्रातुं त्वमेव ईशिषे, त्वमेव समर्थोऽसि इति अभिप्रायः। त्वमेव शक्तोऽसि इत्यर्थः। ईश ऐश्वर्ये इति धातोः लटि थासि थास् प्रत्यये कृते एवं रूपो भवति। ईशिषे इति रूपं भवति। तत्र प्रतिवस्तूपमाम् उपन्यस्यति माघः। कथयति क्षपातमस्काण्डमलीमसं। क्षपायाः अर्थात् रात्र्याः तमस्काण्डैः तमस्समूहैः तमोवर्गैः मलीमसं मलिनं नभः आकाशं क्षालयितुं
पवित्रयितुं स्वच्छं कर्तुं रवेः ऋते रविं विना कः क्षमेत, को वा समर्थो भवेत्। यथा रात्रौ अन्धकारविहितं यत् तमः तेन मलिनम् आकाशं मलिनं सञ्जातम् आकाशं स्वच्छं कर्तुं यथा रविं विना नान्यः कश्चन शक्नोति, तद्वदेव लोककण्टकान् सर्वान् अपि संहर्तुं त्वां विना कश्चन अन्यो न समर्थः इति अस्य श्लोकस्य अभिप्रायो विद्यते। यथा पूर्वोक्तं तथैव अत्र प्रतिवस्तूपमा इति अलङ्कारोऽत्र विद्यते इति अवगन्तव्यम्। अस्तु तावत् अग्रे सरामः। इदानीं स्तुतिनिन्दात्मकं श्लोकं निबध्नाति महाकविः। करोति कंसादिमहीभृतां वधाज्जनो मृगाणामिव यत्तपस्तवं हरे हिरण्याक्षपुरःसरासुरद्विपद्विषः प्रत्युत सा तिरस्क्रिया। हे हरे, हे श्रीकृष्ण, जनः अयं लोकः मृगाणामिव क्षुद्रपशूनामिव हरिणादिक्षुद्रपशूनामिव विद्यमानानां कंसादिमहाराज्ञां वधात् संहारात् हेतोः तव यत् स्तवं करोति, तव यत् स्तोत्रम् अयं लोकः करोति, त्वां ये खलु स्तुवन्ति क्षुद्रमृगाणां हरिणादीनां वधात्। यथा सिंहं कश्चन स्तौति चेत् यथा भवति, तथैव कंसादिक्षुद्रमहाराज्ञां वधाद्धेतोः ये खलु त्वां स्तुवन्ति, ते वस्तुतः तेषां स्तुतिः वस्तुतः तव तिरस्क्रिया एव, तव तिरस्कार एव। किमर्थम् इति चेदाह हिरण्याक्षप्रभृतीनाम् इत्यर्थः। हिरण्यकशिपुप्रभृतीनाम् असुरद्वीपानां मदोद्धत असुराणां दानवानां द्विपः अर्थात् गजः, मदोद्धतो गजः, मदपूरितं गजं संहर्तुं केवलं सिंह एव शक्नोति। यः खलु सिंहः वने मदभरितगजान् संहर्तुं शक्नोति, तं सिंहं यदि कश्चन हरिणघाती इति स्तौति चेत् तत्तु तस्य सिंहस्य तिरस्कार एव भवति खलु। यः गजसंहर्तारं सिंहं यदि कश्चन मृगहन्तकः इत्येव कथयति चेत्, इत्येव स्तौति चेत्, यथा तस्य सिंहस्य कृते तत् तिरस्कारः सम्भवति, तद्वदेव हिरण्याक्षहिरण्यकशिपुप्रभृतीनाम् असुरगजानां मदोद्धत असुराणां संहर्तारं त्वां यदेते जनाः कंसादि क्षुद्राणां जनानां संहाराद्धेतोः त्वां स्तुवन्ति, तत्तु वस्तुतः तत्स्तोत्रं तव तिरस्क्रिया एव भवति, अवमान एव भवति इति अभिप्रायः। मृगारिं वा मृगेन्द्रं वा द्वयं व्याहरतां सतां तस्य द्वयमपि क्रीडादलितदन्तिनः इति वल्लभदेवाः संवादमेकं प्रददुः। तथैव यथा मतङ्गजयूथधारिणः, मतङ्गजः अर्थात् गजः, गजसमूहं यः नाशयति, तादृशस्य सिंहस्य मृगाणां हरिणानां वधात् यत् पौरुषवर्णनं प्रत्युत हासाय, तद्वदेव कंसादिवधनिमित्तं यत् तव कृते स्तुतिः निबध्यते, सा स्तुतिः वस्तुतः तव तिरस्क्रिया एव भवति। तदेव आह मल्लिनाथोऽपि गजघातिनः सिंहस्य मृगवधवर्णनमिव महासुरहन्तुः महासुराणां हन्तुः तव कंसादिक्षुद्रनृपवधवर्णनं तिरस्कार एव इति सुन्दरोऽयं श्लोकः महाकविना नारदमुखेन निबद्धः इति एतावदेव उक्त्वा एतद्दिवसीयस्य उपाख्यानस्य मङ्गलं वितनोमि। धन्यवादाः।